बालग्रहरक्षास्तोत्रम्। आदाय कृष्णं सन्त्रस्ता यशोदापि द्विजोत्तम गोपुच्छं ब्राह्म्यहस्तेन बालदोषमपाकरोत्। गोकरीशमुपादाय नन्दगोपोऽपि मस्तके कृष्णस्य प्रददौ रक्षां कुर्वित् एतदुदीर्यन्। नन्दगोप उवाच रक्षतु त्वामशेषाणां भूतानां प्रभवो हरिः यस्य नाभिसमुद्भूत पङ्कजादभव जगत्। येन द्रष्टाङ्ग्रविद्रुता धारयत्यवनी जगत् वराहरूपदृग्देव सत्त्वां रक्षतु केशवः। नकाङ्कुरविनिर्भिन्न वैरिवक्षस्थलो विभुः नृसिंहरूपी सर्वत्र रक्षतु त्वां जनार्दनः। वामनो रक्षतु सदा भवन्तं यः क्षणादभूत् त्रिविक्रमः क्रमाकान्त त्रैलोक्यस्वरदायुधः। शिरस्ते पातु गोविन्दः कटं रक्षतु केशवः गुह्यं सजठरं विष्णुर्जङ्गे पादो जनार्दनः। मुखं बाहु प्रबाहु च मनः सर्वेन्द्रियाणि च रक्षत् व्याहतैश्चर्यस्तव नारायणो व्ययः। शङ्खचक्रगदापाने शङ्खनादहताक्षयं गच्छन्तु प्रेतकूष्मा कूष्माण्डराक्षसा ये ते तव हिताः। त्वां पातु दिक्षु वैकुण्ठो विदिक्षु मधुसूदनः ऋषिकेशोऽम्बरे भूमौ रक्षतु त्वां महीधरः। श्रीपराशर उवाच एवं कृतस्वस्यत्ययनो नन्दगोपेन बालकः शायितशकटस्यादो बालपर्याङ्किकातले वनमाली गति साङ्गी सङ्ग्रीचक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरक्षतु। श्री श्री शुभं भूयात् इति बालग्रहरक्षा स्तोत्रम्।